హాయ్ అండి అందరికీ నమస్కారం వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఈరోజు దీపావళి సోమవారం కలిసి వచ్చిన సందర్భంగా వినవలసిన అలాగే చదవవలసిన లింగాష్టకం శివాష్టకం ఎలా పఠించాలో తెలుసుకుందాము ముందుగా నా ఛానల్ను చూస్తుంటే తప్పకుండా నా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి వీడియోను చివరి వరకు చూడండి లింగాష్టకం ఆరంభ ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम् देवमुनी प्रवराचितलिङ्गं कामदहं करुणाकरलिङ्गं रावणदर्पविनाशनलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम् सर्वसुगन्धसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम् कनकमहामणिभूषितलिङ्गं पणिपतिवेष्टितशोभितलिङ्गं दक्ष सुयज्ञविनाशनलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं देवगणार्चितसेवितलिङ्गं भावैर्भक्ति तिभिरेव च लिङ्गम् दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् सुरगुरु सुरवर सुरगुरुसुरवरपूजितलिङ्गम् सुरवनपुष्पसदार्चितलिङ्गम् परात्परं परमात्मकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् इति लिङ्गाष्टकं सम्पूर्णः शिवाष्टकम् आरम्भः प्रभुं प्राणनादं विभुं विश्वनादं जगन्नादनादं सदानन्दभाजम् भवद्भव्यभूतेश्वरं भूतनादं शिवं शङ्करं शम्भुमिशानमीडे गलेरुण्डमालं तनौ सर्पजालं महाकालकालं गणेशादिपालं जटाजूटगङ्गोत्तरं गैर्विशालं शिवं शङ्करं शम्भुमिशानमीडे मुदामाकरं मण्डनं मण्डयन्तं महामण्डलं भस्मभूषादरन्तम् अनादिम् अह्यपारं महामोहमारं शिवं शङ्करं शम्भुमीशानमीडे तटादोनिवासं महाटाटहासं महापापनाशं सदा सुप्रकाशं गिरीशं गणेशं सुरेशं महेशं शिवं शङ्करं शम्भुमीशानमिडे गिरीन्द्रात्मजा संगृहीतार्ददेहं गिरौ संस्थितं सर्वदा सन्निगेहं परब्रह्मब्रह्मादिभिर्वन्द्यमानं शिवं शङ्करं शम्भुमीशानमीडे कपालं त्रिशूलं कराभ्यां ददानं पदां भोजनं रायं कामं ददानम् बलीवर्धयानं सुरानः प्रदानं शिवं शङ्करं शम्भुमि शानमीडे शरच्चन्द्रगात्रं गुणानन्दपात्रं त्रिनेत्रं पवित्रं धनैष्यस्य मित्रम् अपर्णा कलत्रं चरित्रं विचित्रं शिवं शङ्करं शम्भुमि शानमीडे हरं सर्पहारं चिता भूविहारं भवं वेदसारं सदा निर्विकारं श्मशाने वसन्तं मनोजं दहन्तमिवं शङ्करं शम्भुमीशानमीडे स्तवं यः प्रभाते नरः पटे पटेस्सर्वदा भर्गभावानुरक्तः सपुत्रं धनं दान्यमित्रं कलत् विचित्रै विचित्र्यसमाराध्यमोक्षं प्रयाति इति शिवाष्टकं सम्पूर्णः